उद्यच्छामो गेहे गेहे सुमङ्गलगुढिं वयं कुर्महे नववर्ष स्वागतं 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 कुर्महे नववर्ष स्वागतम्। सुदिचैत्रे प्रतिपत्तिथिर्हिनो वर्षारम्भदिनं नवपर्णसुमैः समाभृतोऽस्ति वसन्तसमयोऽयम्। सुदिचैत्रे प्रतिपत्तिथिर्हिनो वर्षारम्भदिनं नवपर्णसुमैः समाभृतोऽस्ति वसन्तसमयोऽयम्। उद्यच्छामो गेहे गेहे सुमङ्गलगुढिं वयम् उद्यच्छामो गेहे गेहे सुमङ्गलगुढिं वयं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतम्। विजयदिनमिदं चक्रवर्तिनः शालिवाहनस्य शककर्ता यो भवत्प्रसिद्धः शकान् पराजित्य। विजयदिनमिदं चक्रवर्तिनः शालिवाहनस्य शककर्ता यो भवत्प्रसिद्धः शकान् पराजित्य। ज्योतिर्विद्भिः शकगणनायाः कृतं चानुसरणम् ज्योतिर्विद्भिः शकगणनायाः कृतं चानुसरणं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतम्। आम्रपल्लवं सनिम्बपत्रं मालापटसहितं वंशाग्रे सन्नाय सकलशं सृजामो गुढिं च। आम्रपल्लवं सनिम्बपत्रं मालापटसहितं वंशाग्रे सन्नाय सकलशं सृजामो गुढिं च। सुमण्डितां सम्पूज्य गुढिन्ताम् उद्यच्छामो वयम् सुमण्डितां सम्पूज्य गुढिन्ताम् उद्यच्छामो वयम् कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतम्। अश्नीमो निम्बस्य प्रातः पेशलपत्राणि च आरोग्यार्थं हिङ्गुयवानि जीरकादिभिः सह। अश्नीमो निम्बस्य प्रातः पेशलपत्राणि च आरोग्यार्थं हिङ्गुयवानि जीरकादिभिः सह। पञ्चाङ्गपूजनं च कुर्महे वर्षफलश्रवणम् पञ्चाङ्गपूजनं च कुर्महे वर्षफलश्रवणं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतं कुर्महे नववर्ष स्वागतम्। उद्यतेऽप्यथो गौरी शिवयोः परिणय दिवसोऽयम् उद्यतेऽप्यथो गौरी शिवयोः परिणय दिवसोऽयम्। श्रीरामः कृतवान् दिवसेऽस्मिन् बालेर्निर्दलनम् श्रीरामः कृतवान् दिवसेऽस्मिन् बालेर्निर्दलनम्। मन्यते बुधैः सृष्टेरस्या इदमारम्भदिनम् मन्यते बुधैः सृष्टेरस्या इदमारम्भदिनम्। कुर्महे नववर्ष स्वागतं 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 कुर्महे नववर्ष स्वागतम्।